देवकी कृतं श्रीकृष्णस्तोत्रम् देवक्युवाच रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्यगच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांसदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विधान्मधुसूदनः समुद्विजे भवद्वेतो कंसादहमधीरधीः उपसंहर विश्वात्मन्नदो रूपमलौकिकम् शङ्खचक्रगदापदमं श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगोभू दहो नृलोकस्य विडम्बनं हि तत् श्रीकृष्णचरितम् वसुदेवदेवकी नन्द यशोदानन्ददायकं वन्दे योगेश्वरं कृष्णं गीतापीयूषदायकं कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहं पूतनाधेनुकादीन्यः कंसप्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनं गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरं सान्दीपनिं गुरुं भक्त्या यस्तुस्तोषयदुत्तमः शिष्योत्तमं दमादर्शं वन्देऽहं भक्तितः सदा पार्थान् युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रेणुर्जनं कर्तव्यं योदिदेशस्तं यदुश्रेष्ठं नमाम्यहं सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवादरदयो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदं पाण्डवारक्षिता येन समाश्वस्ता च द्रौपदी निहताः कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदापद्मं धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षते मम मानसं विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरितयस्तथा
सफलं जनमतस्त्यास्ति निश्चितात्र मतिर्मम रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्म ज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याति भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्यगच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांसदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विधान्मधुसूदनः समुद्विजे भवद्वेतो कंसादहमधीरधीः उपसंहर विश्वात्मन्नदो रूपमलौकिकम् शङ्खचक्रगदापदमं श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगोभू दहो नृलोकस्य विडम्बनं हि तत् श्रीकृष्णचरितम् वसुदेवदेवकी नन्द यशोदानन्ददायकं वन्दे योगेश्वरं कृष्णं गीतापीयूषदायकं कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहं पूतनाधेनुकादीन्यः कंसप्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनं गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरं सान्दीपनिं गुरुं भक्त्या यस्तुस्तोषयदुत्तमः शिष्योत्तमं दमादर्शं वन्देऽहं भक्तितः सदा पार्थान् युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रेणुर्जनं कर्तव्यं योदिदेशस्तं यदुश्रेष्ठं नमाम्यहं सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवादरदयो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदं पाण्डवारक्षिता येन समाश्वस्ता च द्रौपदी निहताः कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदापद्मं धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षते मम मानसं विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरितयस्तथा सफलं जनमतस्त्यास्ति
निश्चितात्र मतिर्मम रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्म ज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् नाद्य गच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांसदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विधान् मधुसूदनः समुद्विजे भवद्वेतो कंसादहमधीरधीः उपसंहर विश्वात्मन्नदो रूपमलौकिकम् शङ्खचक्रगदापदमं श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् श्रीकृष्णचरितं वसुदेवदेवकी नन्द यशोदानन्ददायकं वन्दे योगेश्वरं कृष्णं गीतापीयूषदायकं कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहं पूतनाधेनुकादीन्यः कंसप्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनं गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरं सान्दीपनिं गुरुं भक्त्या यस्तुस्तोषयदुत्तमः शिष्योत्तमं दमादर्शं वन्देऽहं भक्तितः सदा पार्थान् युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रेणुर्जनं कर्तव्यं योदिदेशस्तं यदुश्रेष्ठं नमाम्यहं सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवादरदयो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् यो हन्नमामि तं कृष्णं राजनीतिविशारदं पाण्डवारक्षिता येन समाश्वस्ता च द्रौपदी निहताः कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदापद्मं धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षते मम मानसं विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरितयस्तथा सफलं जनमतस्त्यास्ति
निश्चितात्र मतिर्मम रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्म ज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् नाद्यगच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांसदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विधान्मधुसूदनः समुद्विजे भवद्वेतो कंसादहमधीरधीः उपसंहर विश्वात्मन्नदो रूपमलौकिकम् शङ्खचक्रगदापदमं श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगोभू दहो नृलोकस्य विडम्बनं हि तत् श्रीकृष्णचरितं वसुदेवदेवकी नन्द यशोदानन्ददायकं वन्दे योगेश्वरं कृष्णं गीतापीयूषदायकं कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहम् पूतनाधेनुकादीन्यः कंसप्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनं गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान् धेनुर्नमाम्यच्युतमीश्वरं सान्दीपनिं गुरुं भक्त्या यस्तुष्टोषयदुत्तमः शिष्योत्तमं दमादर्शं वन्देऽहं भक्तितः सदा पार्थान् युधिष्ठिरादीन् यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रेणुर्जनं कर्तव्यं योदिदेशस्तं यदुश्रेष्ठं नमाम्यहम् सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवादरदयो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् यो हन्नमामि तं कृष्णं राजनीतिविशारदं पाण्डवारक्षिता येन समाश्वस्ता च द्रौपदी निहताः कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदापद्मं धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षते मम मानसं विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरितयस्तथा सफलं जन्म तस्यास्ति
निश्चितात्र मतिर्मम रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्म ज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्यगच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांसदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विधान् मधुसूदनः समुद्विजे भवद्वेतो कंसादहमधीरधीः उपसंहर विश्वात्मन्नदो रूपमलौकिकम् शङ्खचक्रगदापदमं श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगोभू दहो नृलोकस्य विडम्बनं हि तत् श्रीकृष्णचरितं वसुदेवदेवकी नन्द यशोदानन्ददायकं वन्दे योगेश्वरं कृष्णं गीतापीयूषदायकं कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहं पूतनाधेनुकादीन्यः कंसप्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनं गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरं सान्दीपनिं गुरुं भक्त्या यस्तुस्तोषयदुत्तमः शिष्योत्तमं दमादर्शं वन्देऽहं भक्तितः सदा पार्थान् युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधारायते नमः मोहपङ्के निमग्नं तं विषीदन्तं रेणुर्जनं कर्तव्यं योदिदेशस्तं यदुश्रेष्ठं नमाम्यहं सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवादरदयो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदं पाण्डवारक्षिता येन समाश्वस्ता च द्रौपदी निहताः कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदापद्मं धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षते मम मानसं विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरितयस्तथा सफलं जनमतस्त्यास्ति
निश्चितात्र मतिर्मम रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्यगच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांसदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विधान्मधुसूदनः समुद्विजे भवद्वेतो कंसादहमधीरधीः उपसंहर विश्वात्मन्नदो रूपमलौकिकम् शङ्खचक्रगदापदमं श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगोभू दहो नृलोकस्य विडम्बनं हि तत् श्रीकृष्णचरितम् वसुदेवदेवकी नन्द यशोदानन्ददायकं वन्दे योगेश्वरं कृष्णं गीतापीयूषदायकं कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहं पूतनाधेनुकादीन्यः कंसप्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनं गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरं सान्दीपनिं गुरुं भक्त्या यस्तुस्तोषयदुत्तमः शिष्योत्तमं दमादर्शं वन्देऽहं भक्तितः सदा पार्थान् युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रेणुर्जनं कर्तव्यं योदिदेशस्तं यदुश्रेष्ठं नमाम्यहं सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवादरदयो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदं पाण्डवारक्षिता येन समाश्वस्ता च द्रौपदी निहताः कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदापद्मं धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षते मम मानसं विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरितयस्तथा सफलं जन्म तस्यास्ति
निश्चितात्र मतिर्मम रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्म ज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् नाद्य गच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः शेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांसदृशां कृषिष्ठाः जन्मते मय्यसौ पापो मा विधान् मधुसूदनः समुद्विजे भवद्वेतो कंसादहमधीरधीः उपसंहर विश्वात्मन्नदो रूपमलौकिकम् शङ्खचक्रगदापदमं श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगोभू दहो नृलोकस्य विडम्बनं हि तत् श्रीकृष्णचरितं वसुदेवदेवकी नन्द यशोदानन्ददायकं वन्दे योगेश्वरं कृष्णं गीतापीयूषदायकं कंसकारागृहे जन्म यस्य बाल्यं च गोकुले द्वारकायां कर्मयोगस्तं कृष्णं प्रणमाम्यहं पूतनाधेनुकादीन्यः कंसप्रेरितराक्षसान् जघानलीलया वन्दे तमहं यदुनन्दनं गोकुलं बाललीलाभिस्तोषयन्तं सुरेश्वरं रक्षन्तं धेनुपान्धेनुर्नमाम्यच्युतमीश्वरं सान्दीपनिं गुरुं भक्त्या यस्तुस्तोषयदुत्तमः शिष्योत्तमं दमादर्शं वन्देऽहं भक्तितः सदा पार्थान् युधिष्ठिरादीन्यः सत्यधर्मपथे स्थितान् आधारं दत्तवान् तस्मै दीनाधाराय ते नमः मोहपङ्के निमग्नं तं विषीदन्तं रेणुर्जनं कर्तव्यं योदिदेशस्तं यदुश्रेष्ठं नमाम्यहं सतां संरक्षणार्थाय दुष्टान् दण्डयितुं तथा स्वर्गादवादरदयो वै तस्मै कृष्णाय ते नमः शिशुपालजरासन्ध कंसचाणूरमुष्टिकान् योऽहन्नमामि तं कृष्णं राजनीतिविशारदं पाण्डवारक्षिता येन समाश्वस्ता च द्रौपदी निहताः कौरवास्तस्मै गोविन्दाय नमो नमः यो वेदोपनिषत्सारं गीताख्यं जगते ददौ तस्मै पूर्णावताराय श्रीकृष्णाय नमो नमः शङ्खचक्रगदापद्मं धारिणं श्यामसुन्दरं श्रीकृष्णं सगुणं द्रष्टुं काङ्क्षते मम मानसं विश्वाधारं वासुदेवं सर्वव्यापिनमीश्वरं सच्चिदानन्दमूर्तित्वां वन्देऽहं सादरं प्रभो श्रीकृष्णचरितं दिव्यं श्रुत्वा चरितयस्तथा सफलं जन्म तस्यास्ति निश्चितात्र मतिर्मम।